ओम अस्य श्री राम रक्षा स्तोत्र मंत्रस्य बुध कौशिक ऋषि श्री सीता राम चंद्रो देवता अनुष्टुप छंदः सीता शक्ति श्रीमद् हनुमान कीलकम् श्री राम चंद्र प्रीत्यर्थे राम रक्षा स्तोत्र जपे विनियोगः अथ ध्यानम् ध्यायेदाजानुबाहुम् कृतशरधनुषम् बद्धपद्मासनस्थम् पीतं वासोवसानम् नवकमलदलत्पर्दिनेत्रम् प्रसन्नम् वामाङ्कारूसीताङ्खतमलमिलल्लोचनम् नीलदाभम् नानालङ्कार दधतमुरुजटा मण्डलं रामचन्द्रम् इति ध्यानम् चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं एक पुंसाम् महापातकनाशनम् ध्यात्वा नीलोत्पलश्यामम् रामम् राजीवलोचनम् जानकी लक्ष्मणोपेतम् सासितूणधनुर्बाणपाणि सासितूणधनुर्बाणपाणिनक्तञ्चरान्तकम् स्वलीलया जगत्रातुमाविर्भूतमजम् विभुम् रामरक्षाम् पठेम् प्राज्ञः पापगनीम सर्वका शिरो मे राघव पातु बालन्दशरथात्मजः कौसल्येयो दृशौ पातु विश्वामित्रप्रियश्रुती घ्राणम् पातु मखत्राताम् मुखम् सौमित्रिवत्सलः जिह्वा पातु कण्ठम् स्कंदौ दिव्यायुध पातु भुजौ भगनेश कार्मुकः करौ सीतापति पातु हृदयं जामदग्नजित् मध्यं पातु करध्वंसी नाभिं जाम्बवदाश्रयः सुग्रीवे च कटी पातु सक्तिनी हनुमत् प्रभु ऊरु रघु उत्तमः पातु रक्षः कुलविनाशकृत् जानुनी सेतुत्तु जंगे विभीषण मुखात पातु रामो पाोंखिल वपु नाम बलोपेता रक्षाम्य सुकृति पठे सुखी पुत्री विनयी भव पाताल व्योमचारिण्छ न द्रष्टुम शक्तास्ते रक्षित रामति राद्रेतिमचंद्रेतिम राम राम नरों लिप्यते पाप भुक्ति मुक्ति च विंदती जगज्जत्रेकमंत्रेण ना राम ना यंठे धारे त स्थात् सर्वसिद्धयः वज्रपञ्जरनामेदं यो रामकवचं स्मरेत् अव्याहताज्ञ सर्वत्र लभते जय मङ्गलम् आदिष्टवान्न स्वप्ने राम रक्षामि मां हरः तथा लिखितवान् प्राप्तः प्रबुद्धो बुध आरामः कल्पवृक्षाणाम् रामस्य कलापदाम् अभिरामस्त्रिलोकानां राम श्रीमान्सनप्रभो तरुणौ रूपसम्पन्नौ सुकुमारौ महाबलौ पुण्डरीकविशालाक्षौ चीरकृष्णाजिनाम्बरौ फलमूलाशिनौ दान्तौ तापसौ ब्रह्मचारिणौ पुत्रौ दशरथस्यैतौ भ्रातरौ रामलक्ष्मणौ शरण्यौ सर्वसत्त्वानां श्रेष्ठौ सर्वधनुष्मताम् रक्षकुलनिहन्तारौ रायेतान्नो रघूत्तमौ आत्तसज्जधनुषा विशुस्पृशावक्षया शुगनिषङ्गसङ्गिनौ रक्षणाय मम रामलक्ष्मणावग्रतः पति सदैव गच्छताम् तन्नद्धवची खड्गी चावबाणधरो युवा गच्छन् मनोरथोऽस्माकं रामः पातु स लक्ष्मणः रामो दाशरथिशूरो लक्ष्मणानुचरो बलि काकुत्तं पुरुषः पूर्ण वेदान्त वेद्यो वेदान्तवेद्यो यज्ञेश पुराणपुरुषोत्तमः जानकी वल्लभ श्रीमान् अप्रमेय पराक्रमः इत्येतानि च पन्नित्यम् मद्भक्त श्रद्धयान्विता अश्वमेधादिकम् पुण्यम् सम्प्राप्नोति न संशय रामम् दूर्वादलश्यामम् पद्माक्षम् पीतवाससं स्तुवन्ति नामभिर्दिव्यै न तेः संसारिणो नरः क्रीमम् लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरम् काकुत्स्थं करुणार्णवम् गुणनिधिं विप्रप्रियं धार्मिकम् राजेन्द्रं सत्यसंधं, दशरथतनयं श्यामलं, शान्तमूर्तिम् वन्दे लोकाभिरामम् रघुकुलतिलकम् राघवं रावणारी रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नाताय सीताया पतये नमः श्रीराम राम रघुनन्दन राम राम श्रीराम राम भरताग्रज राम राम श्रीराम रणकर्कश राम राम श्रीराम श्री राम शरणं श्री भव राम श्री राम श्रीरामचन्द्रचरणौ मनसा स्मरामि श्रीरामचन्द्रचरणौ वचसा गृह्णामि श्रीरामचन्द्रचरणौ शिरसा नमामि श्रीरामचन्द्रचरणौ शरणं प्रपद्ये माता रामो मत्पिता रामचन्द्रः स्वामी रामो मत्सा रामचंद्रर्वस्व मे रामचंद्रो दयालुर्न्यं जाने न जाने, जाने। दक्षिणे वामे तु तो पुरतो पुतो तं वंदे रघुनंदनम काभिरामम् रणरङ्गधीरम् राजीवनेत्रम् रघुवंशनाथम् कारुण्यरूपम् करुणाकरन्दम् श्रीरामचन्द्रचरणौ शरणम् प्रपद्ये नो मारुततुल्यवेगम् इष्टेन्द्रियम् बुद्धिमताम् वरिष्ठम् वातात्वजं वानरयूतमुख्यं। श्रीरामदूतं शरणं प्रपद्ये पूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्यकविता शाखां वन्दे वाल्मीकिकोकिलम् आपदामपार्तारं दातारं सर्वसम्पदाम् लोकाभिरामम् श्रीरामम् भूयो भूयो न माह्यम् भर्जनम् भव बीजानाम् अर्जनं सुखसम्पदाम् सर्जनं यमदूतानां राम रामेति गर्जनम् रामो राजमणि सदा विजयते रामम् रमेशम् भजे रामेणाभियतान्निशाचरचमु रामाय तस्मै नमः रामान्नास्ति परायणम् परतरं रामस्य दासोऽस्म्यहम् रामे चित्तलयः सदा भवतु मे भो राम मामोधर राम रामेति रामेति रमे रामे, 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 रामे मनोरमे सहस्ररा सहस्रनाम तत्तुल्यं रामनाम वराणने श्रीबुधकौशिकऋषिविरचितम् श्रीरामरक्षास्तोत्रम् श्रीसीतारामचन्द्रार्पणमस्तु